श्रीगुप्तरोगनिवारणमहास्तोत्रम्। नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वगुप्तरोगनाशनाय नमः। ॐ नमः शिवाय शम्भवे रोगपीडाविनाशिने। श्रीं ह्रीं क्लीं कामेश्वर्यै नमः। ध्यानम् ध्यायेद्दीप्तं त्रिनयनमृतां शुशुभप्रभं वैद्येश्वरं करं भोजदिव्यौषधिविभूषितं पीडितानां शरीरस्थं दोषजालं दहन्तकम् करुणारससम्पूर्णं धन्वन्तरीमुपास्महे। श्रीगुप्तरोगनिवारणमहास्तोत्रस्य भगवान् धन्वन्तरिपेशिः अनुष्टुप् छन्दः श्रीवैद्यनाथो देवता। ह्रीं बीजं श्रीं शक्तिजं ह्रीं कीलकं गुप्तरोगनिवारणार्थे जपे विनियोग। परिवेशये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे। श्रीवैद्यनाथ देवताये नमः हृदि। ह्रीं बीजाय नमः गुह्ये। श्रीं शक्तये नमः पादयोः। क्लीं कीलकाय नमः सर्वाङ्गे। मध्यमाभ्यां नमः। ॐ ऐमनामिकाभ्यां नमः। ॐ सौकनिष्ठिकाभ्यां नमः। ॐ फट्करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः। ॐ ह्रीं हृदयाय नमः। ॐ श्रीं शिरसे स्वाहा। ॐ क्लीं शिखायै वषट्। ॐ ऐं कवचाय हुम्। ॐ सौः नेत्रत्रयाय वौषट्। ॐ फट् अस्त्राय पय अर्कर। वीरोगदोष हरिदेव वैद्यनाथ नमोऽस्तु ते। शरीरे दुःखं शीघ्रं नाशय नाशय। श्रीं बलं देहि मे नित्यं धैर्यं सौख्यं च देहि मे। ह्रीं कामरोगपीडान्तं विनाशय कृपानिधे। बुद्ध्यदोषसमुत्पन्नपीडाबन्धविमोचकम् महादिव्यं कीलकं परिकीर्तितं। यः पठेत् सततं भक्त्या तस्य रोगः प्रणश्यति। मनश्च निर्मलं भूत्वा सुखं शान्तिं च विन्दति। कुञ्जिका वैद्यनाथाय गुप्तरोगविनाशिने। समायुक्तं देहं दुःखसमन्वितं उद्वद्भक्ति
नित्या शुद्धिमायाति वैद्यनाथ नमोऽस्तु ते भजन् दोषजं वापि पित्तवातकफोद्भवम् सर्वं नाशय मे रोगं धन्वन्तरि दयानिधे तुल्यपीडां महाभोगार्वणोदन्यसमन्वितां विरक्तं शम्भुरूपेण कृपया भक्तवत्सल रक्तदोषसमुत्पन्नां वेदनां दारुणां प्रभो वन्नाम स्मरणादेव नश्यत्याशु न संशयः दुर्बलं मे शरीरं च चित्पुर्यं त्वत्प्रसादान् महावैद्य पुनः सौख्यं प्रजायते हक्ष्मकुष्ठप्रमेहाद्या गुप्तरोगाश्च दारुणा दूरं पलायन्ते सर्वे त्वदीयं स्तवदं श्रुत्वा शुचिर्भूत्वा जपेन्नित्यं श्रद्धा भक्तिसमन्वितः तस्य रोगो विनश्येत्तेजो वृद्धिश्च जायते आरोग्यं आयुषवृद्धिं सौभाग्यं सुखसम्पदः लभते मानवो नित्यं स्तात्रस्यास्य प्रभावतः फलश्रुतिर्यत्पथे पादेरुत्थाय श्रद्धया संयतेन्द्रिय गुप्तरोगविनिर्मुक्तः सुखे दीर्घायुरातुया शुरुयान्नित्यं स्वात्मैतत्समाधृतः अस्य तिगिरानियस्यै श्रीशान्तिश्च प्रदायते